Janaya Namah. श्री गणेशाय नमः। ओम लं नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वविदं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं, ऋतं वचमि सत्यं वचमि, अवत्वं माम् अववक्त्रारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजातमवशिष्यम् अवपश्यातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्भरातात् अवाद्धरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वं आनन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दादितियोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि, सर्वं जगदिदं तत्तो जायते, सर्वं जगदिदं त्वत्तत्तिष्ठति, सर्वं जगदिदं त्वयि लयमिष्यति, सर्वं जगदिदं त्वयि प्रत्येति, त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं वस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थरोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मास्त्वं विष्णोस्त्वं रुद्रास्त्वं इन्द्रास्त्वं अग्नेस्त्वं वायुस्त्वं सूर्यास्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो। गणादीन्पूर्वमुच्चार्य वर्णादेस्तदनन्तरम् अनुश्वारः परतरः अरुधेन्दुलसितं तारेण रुद्भम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुश्वारः शान्तरूपं बिन्दुत्वरूपं नादः सन्दानं सगुहिता सन्धिः शेषा गणेशविद्या गणकर्षिः निचृग्दायत्री छन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमं कुशधारिणीं रदं च वरदं हस्ते विभ्राणां मूषकध्वजं रक्तं लम्बोदरं सुर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्परम् एवं ध्यायेति यो नित्यं सह योगिं योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमतपतये। नमस्ते अस्तु लम्बोधराय एकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमः। ॐ गङ्गणपतये नमः। गजाननं भूतगणादिसेवितं कपित्तजम्बूफलचारुभक्षणमुमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं। सङ्कल्पः।
विष्णुर विष्णुर विष्णु श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञया प्रवर्तमानस्य ब्रह्मणो ने द्वितीय परार्धे श्रीश्वेतवाराह कल्पे वैवस्वतमन्त्रे अष्टाविंशतितमे कलियुगे प्रथमचरणे भारतवर्षे भरतखण्डे आर्यावर्तैकदेशान्तर्ग ब्रह्मावर्तैकदेशे पुण्यप्रदेशे ओंकारमलेश्वरगिरिजाक्षेत्रे ज्योतिर्लिङ्गचरणसन्निधौ भगवते श्री महागणपतिदेवताः गजानंद देवताः चरणसन्निधौ रविरदक्षिणायने वर्षा ऋतु महामंगल्यप्रदमाश्वत्तमे मासे भाद्रपदमासे भादौ मासे शुभेहे कृष्णपक्षे आद्य चतुर्थीयायां वारः श्रेष्ठः चंद्रवा सोमवासरे हे जजमानस्य गोत्राय सांकृतिगोत्राय रमा शिवशंकर यजमानस्य श्री रंग विनय पिपरकरह गर्गगोत्राय जितेन्द्र मलिक नागस्याह गोत्राय वैभव मधुकर भ्रामरे कश्यप गोत्राय समीर डेडियाह कश्यप गोत्रह सदानंद विविरक्तामतः नंदीगोत्राय परिवाराय तेजश्री एष विराक्त विरक्तामतः मैत्रीय एष विरक्तामतः युक्ता एष विरक्तामतः विश्वनाथ एष विरक्तामतः माहेश्वरी वि विरक्तामतः गोत्राय यजमानाय रोहनः शशिकांत मैस्त्री कश्यप गोत्राय नितिन यसन यन यशवंतः टंडेलः कश्यप गोत्राय प्रदीप यसन यशवंतः टंडेलः कश्यप गोत्राय आशीष भावना यशवंत टंडेलः कश्यप गोत्राय श्रुति सिद्धनुरः पिशी विग्रुला गोत्राय जयंत कोटचेया कश्यप गोत्राय खुशी गुशाई भारद्वाज गोत्राय प्रामेला प्रशांत धोड़े कश्यप गोत्राय सुभाष चंद सिंह कश्यप गोत्राय श्याम दुलारी कश्यप गोत्राय व्रजनंदन सिंह कश्यप गोत्राय बलविंदर प्रताप सिंह कश्यप गोत्राय ऋचा सिंह कश्यप गोत्राय किरण सिंह कश्यप गोत्राय काजाना रमेश नागचारी सुपर्णासा गोत्राय स्मृता मुखर्जी भारद्वाज कृष्णावत गोत्राय योगेश जैन कानुगा गोत्राय आशीष बलराम नागपाल कश्यप गोत्राय डालीदास अलीमान गोत्राय बनवारी लाल यादव उनारिय गोत्राय राम गोपाल यादव उनारिया गोत्राय हरिओम यादव उनारिय गोत्राय राजेश प्रसाद गुप्ता कश्यप गोत्राय विवेक ओबेराय भारद्वाज गोत्राय प्रमोद कुमार मोहन प्रजापति गोत्राय जगदीप सिंह सरदार गोत्राय नरसिंह प्रसाद सामंत अत्रेशिया गोत्राय अक्षय अशोक कुमार मकवाना गोत्राय दिव्यांग चंद्रशेखर जोशी धारणक्षा गोत्राय राजीव शर्मा मिथुन राशि कौशिक गोत्राय किरणमयी पेदी पला गोत्राय ऋत्विक मुखर्जी भारद्वाज गोत्राय कौशिक चक्रवर्ती कृष्णात्रेया गोत्राय अश्विन कुमार ठक्कराल अरोड़ा खंत्री कुशल गोत्राय महाश्वेताराय मौद्गिल्य गोत्राय राहुल पाराशर गोत्राय यशवंत गणपत केणी विश्वामित्र गोत्राय गीतांजलि यशवंत केणी विश्वामित्र गोत्राय मिलिंद यशवंत केणी विश्वामित्र गोत्राय तुषार यशवंत केणी विश्वामित्र गोत्राय जयश्री तुषार केणी विश्वामित्र गोत्राय अनिवार्द दत्ता मौद्गिल गोत्राय सामला कामथ शिव गोत्राय रविंद्रनाथ कश्यप गोत्राय भरत भोजवानी कश्यप गोत्राय इंद्रजीत सिंहसेनी भेले गोत्राय नवनीत कौरसेनी वनवेते गोत्राय गुरसिमरन कौरसेनी भेले गोत्राय बलतेज सिंह सेनी भेले गोत्राय मुदित गुप्ता कश्यप गोत्राय जयलक्ष्मी गोदावर्ती वशिष्ठ गोत्राय श्रीनिवास राजू गोदावर्ती वशिष्ठ गोत्राय के उमा
उमामहेश्वरी पुष्य नक्षत्र शिवगोत्राय युमा युमा कार्थिक राम अश्लेषा नक्षत्र शिवगोत्राय जी महेश मग नक्षत्र शिवगोत्राय शुगोविंदराजन पुनर्वशु नक्षत्र शिवगोत्राय जी जयंती उठडाडा नक्षत्र शिवगोत्र कुमार पुष्य नक्षत्र शिवगोत्राय मनीष अग्रवाल गर्गगोत्राय राजेश झंबर झुमरांश गोत्राय श्री सचिन रमेश भाई पटेल कश्यप गोत्राय रजनीश महापात्र पाराशर गोत्राय सुधीर कुमार महापात्र पाराशर गोत्राय मीनाती महापात्र पाराशर गोत्राय सोनाली महापत्र पाराशर गोत्राय अमीरजित सिंह कश्यप गोत्राय सुंदीर पाल कश्यप गोत्राय रंजित रामचंद्र देवागड़िया कश्यप गोत्राय शिल्पा हाडी मानी विराज नारागुंड बसवराज नारागुंड ललिता हाडी मानी शंभुलिंगा हाडी मानी सुधीर यादव अच्युत गोत्राय वेंकटेश्वर मिसरो भारद्वाज गोत्राय कविता मंजरी महापात्र भारद्वाज गोत्राय प्रियांशी मिश्रा भारद्वाज गोत्राय आयुष्यमान मिश्रा भारद्वाज गोत्राय सुमित मुरजानी भिंट गोत्राय दीप्ति रविंद्र साहा कश्यप गोत्राय रविंद्र साहा कश्यप गोत्राय अन्या रविंद्र साहा कश्यप गोत्राय रेयांश रविंद्र साहा कश्यप गोत्राय समीर शशिकांत गाठवे कश्यप गोत्राय अरुण नायर कश्यप गोत्राय रिताव्रताकर सांडिल्य गोत्राय विशालाय ए देवेंद्रर शिवगोत्राय देवराजराय गोत्रम गोत्राय रंजितराय गौतम गोत्राय सीमाराय गौतम गोत्राय संचिता बनर्जीराय गौतम गोत्राय मोना श्रेष्ठा कश्यप गोत्राय सुवेंदु मुखर्जी भारद्वाज गोत्राय किशन रमेश बाही ले ललेया कश्यप गोत्राय सुदांतो बेनर्जी सांडिल्य गोत्राय जुली चाको जजमानाय जे चाको जजमानाय जिनी चाको जजमानाय आदित्य सिंह वत्स गोत्राय शेली सोम जजमानाय कृष्ण प्रसाद सूर्य मृदुकुला गोत्राय स्नेहलता सूर्य मृदुकुला गोत्राय देवकी देविक के सूर्य मृदुकुलाय गोत्राय पंकजा सूर्य मृदुकुला गोत्राय जगदम्बा भारद्वाज गोत्राय विद्याभट भारद्वाज गोत्राय आशीष आशीष बलराम नागपाल कश्यप गोत्राय दिनेश कुमार पुरोहित भारद्वाज गोत्राय लोकेश यादव निर्वाण गोत्राय रमेश कुमार यादव निर्वाण गोत्राय अव्यान राव निर्वाण गोत्राय पवित्रा देवी निर्वाण गोत्राय निपुण अनिल थोगड़े कौंडल्य गोत्राय सुधीर कुमार तिवारी कश्यप गोत्राय अर्चना तिवारी कश्यप गोत्राय आयुष तिवारी कश्यप गोत्राय अंजलि तिवारी कश्यप गोत्राय आरुषि जागरोतिया गोत्राय शशांक शशांक जागरोतीय गोत्राय श्रीनिवासन स्वामीनाथन भारद्वाज गोत्राय देवीदास सांडिल्य गोत्राय राजीव चक्रवर्ती गौतम गोत्राय चंद्रशेखर शर्मा सांडिल्य गोत्राय सरला शर्मा सांडिल्य गोत्राय मनीषा शर्मा सांडिल्य गोत्राय दिव्यशेखर शर्मा सांडिल्य गोत्राय प्रणवी शर्मा सांडिल्य गोत्राय प्रणिका शर्मा सांडिल्य गोत्राय कमलेश कुमार गुप्ता कश्यप गोत्राय शशांक गजानन महस वड़े वशिष्ठ गोत्राय दिलीप पवन चतुर्वेदी कश्यप गोत्राय कृषाय पी लाल लाल गोत्राय जूली सिंहा मौद्गल्य गोत्राय धीरेन्द्र सिंह गौर भारद्वाज गोत्राय गोपेन्द्र कुमार चिमराम चिराम गोत्राय इंदुप्रकाश सुपर्णसा गोत्राय चंद्रकला सुपर्णसा गोत्राय विघ्नेश सुपर्णा सा गोत्राय अंकुर गोयल गोत्राय मनीष मोंगिया वशिष्ठ गोत्राय मोनिल स्नेल भाई जोशी
चंद्रार्ती गोत्राय, अशोक सुराणा सुराणा गोत्राय, श्रेया श्रेयांस सुराणा सुराणा गोत्राय, श्रेणिक सुराणा सुराणा गोत्राय, शिल्पा जैन सुराणा गोत्राय, सीमा सुराणा सुराणा गोत्राय, सुरभि सुराणा सुराणा गोत्राय, धनीषा मधु कश्यप गोत्राय, नवीन मधु कश्यप गोत्राय, हर्षा मधु कश्यप गोत्राय, चिराग मधु कश्यप गोत्राय, मीनल मोहन जोशी कौशिक गोत्राय, विपिन कुमार बोराहा कौशल गोत्राय, संयुक्ता बोहरा कौशल गोत्राय, मेघा बाबयाको कौशल गोत्राय, सुमेधा सिंह कौशल गोत्राय, संजय कुमार लोधे गोत्राय, राजेश्वरी श्री शिव गोत्राय, देवाशीष नायक भारद्वाज गोत्राय, गगेश गणगणेश मणि त्रिपाठी सांडिल्य गोत्राय, कपिल अशोक दास गुप्ता बाघ गोत्राय, गौरव राम गोपाल वार्ष्णेय कश्यप गोत्राय, रामकिशन वर्मा सिरभार्यान गोत्राय, विद्या वर्मा सिरभयान गोत्राय, कामिनी वर्मा सिरभयान गोत्राय, आरती वर्मा सिरभयान गोत्राय, टोडर मलनवीना बागड़ी गोत्राय, शैलजा मारुति लाड सोमनाथ गोत्राय, रशिंक जयंती भाई दवे पराशर गोत्राय, प्रदीप कुमार जयस्वाल कश्यप गोत्राय, प्रीतिदेव भक्तुनी पशुपूनुर्ला गोत्राय, नवीन देव भक्तिनी पशुनानी गोत्राय, रायस देव भक्तुनी पशुनुला गोत्राय, के वी विश्वनाथ एन विष्णु विरदान गिरसा गोत्राय, राजेश गणेश झा सांडिल्य गोत्राय, कमलेश कुमार मलिक मांडोरा परिहार गोत्राय, सुदीप बसु गौतम गोत्राय, दीपा अत्रि गोत्राय, शेरसी बसु गौतम गोत्राय, सुमित बसु गौतम गोत्राय, लोपा मुद्रा बसु गौतम गोत्राय, सुतापा बसु गौतम गोत्राय, अनिल सुदाम पाटिल कश्यप गोत्राय, शेलसह वत्स गोत्राय, चेतन सूर्यकांत चवन कश्यप गोत्राय, वीरेंद्र प्रताप सिंह कश्यप गोत्राय, मालती सिंह कश्यप गोत्राय, रीमा सिंह कश्यप गोत्राय, विक्रांत सिंह कश्यप गोत्राय, विवेक प्रताप सिंह कश्यप गोत्राय, जयदीप सिंह हरिभाई चौहान वत्स गोत्राय, चौहान सोनलवेन जयदीप सिंह गोत्राय, सानिर्कधराहा मुदकुल्य गोत्राय, कुंज विजय हरिया मिथुन राशि आद्रा नक्षत्र गोत्राय, सुनील कुमार जशवंत राजपुत्र गोत्राय, सुशील कुमार जसवत राजपुत्र गोत्राय, राजवती जशवत राजपुत्र गोत्राय, रुद्राक्ष राजपूत जसवत राजपूत गोत्राय, कुंजीराम जसवत राजपुत्र पुत्र गोत्राय, सुरेश जसवत राजपूत गोत्राय, वेद प्रकाश राय कश्यप गोत्राय, दुर्गेश शर्मा विशोलीवार गोत्राय, कटारे शीलारानी भार्गव ऋषि गोत्राय, अनूप भारती कश्यप गोत्राय, नपेंद्र सिंह मट्या गोत्राय, सुनीता मट्या गोत्राय, मुदल कृष्ण मट्या गोत्राय, आर्या एन सिंह मट्या गोत्राय, काशीवी सिंह मट्या गोत्राय, प्रमोद कुमारी मट्या गोत्राय, अभिषेक कुमार बुटेरल गोत्राय, कुलजीत कौर कश्यप गोत्राय, नितिन जुगल किशोर सोनी धूमरस गोत्राय, समस्त यजमानस्य भगवते श्री महागणपति देवताः प्रसन्नार्थे ऋण विमोचन महागणपति ऋण मुक्ति गणेश स्तोत्र पाठं च करिष्ये। जयंत कोटेचा कश्यप गोत्राय, नरसिंह प्रसाद सामंत अत्रिशिया गोत्राय, अनिर्बान दत्ता मोद्गल्य गोत्राय, अमरजित सिंह कश्यप गोत्राय, सुरिंदर पाल कश्यप गोत्राय, रंजित रामचंद्र
देवाडिगा कश्यप गोत्राय अनन्या रवींद्र साह कश्यप गोत्राय समीर शशिकांत गावठे कश्यप गोत्राय सुशांतो बेनर्जी शांडिल्य गोत्राय निपुण अनिल थोडगे कौंडल्य गोत्राय गोपेंद्र कुमार चिवरामं चिराम गोत्राय संयुक्ता वोहरा कौशल गोत्राय गंगेश मणि त्रिपाठी शांडिल्य गोत्राय प्रीति देव भक्तुनी पशुपूनुल्ला गोत्राय नवीन देव भक्तुनी पशुपूनुल्ला गोत्राय रायंस देव भक्तुनी पशुपूनुल्ला गोत्राय श्रेयशी बसु गौतम गोत्राय चौहान सोनलबेन जयदीप सिंह गोत्राय सुनील कुमार जसवत राजपूत गोत्राय सुशील कुमार जसवत राजपूत गोत्राय राजवती जसवत राजपूत गोत्राय रुद्राक्ष राजपूत जसवत राजपूत गोत्राय कुंजीराम जसवत राजपूत गोत्राय सुरेशः जसवत राजपूत गोत्राय नृपेन्द्र सिंह मट्टया गोत्राय मृदुल कृष्ण मटया गोत्राय ऋण मुक्ति गणेश स्तोत्रम विनियोगः अस्य श्री ऋण विमोचन महागणपति स्तोत्र मंत्रस्य शुक्राचार्य ऋषि ऋण विमोचन महागणपति देवता अनुष्टुप छंदः ऋण विमोचन महागणपति प्रीत्यर्थे जपे विनियोगः ओम स्मरामि देवदेवेश वक्रतुंड महाबलम षडक्षरम कृपा सिंधु नमामि मृडमुक्तये महागणपति वंदे महासेतुम महाबलम एकमेवा द्वितीयं तु नमामि मृडमुक्तये एकाक्षरम त्वेदंतम एकम ब्रह्म सनातनम महाविघ्नम हरम देव नमामि मृडमुक्तये शुक्लांबरधरम शुक्लवर्णम शुक्लगंधानुलेपनम शुक्लसर्वशुक्लमयम देवम नमामि मृडमुक्तये रक्तांबरम रक्तवर्णम रक्तांगानुलेपनम रक्तपुष्पे पूज्यमानम नमामि मृडमुक्तये कृष्णांबरम कृष्णं वर्णम कृष्णगंधानुलेपनम कृष्णयज्ञोपवीतं च नमामि मृडमुक्तये पीतांबरम पीतवर्णम पीतगंधानुलेपनम पीतपुष्पैः पूज्यमानम नमामि मृडमुक्तये सर्वात्मकं सर्ववर्णं सर्वगंधानुलेपनं सर्वपुष्पे पूज्यमानं नमामि मृडमुक्तये एतदृणहरं स्तोत्रं त्रिशन्दं य पठेन्नर क्षणमाशाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्र दशकं कृत्वा ऋणमुक्तो धनी भवेत् ओम स्मरामि देवदेवेश वक्रतुंड महाबलं षडक्षरं कृपासिन्धु नमामि मृडमुक्तये महागणपति वंदे महासूतं महाबलं एकमेवा द्वितीयं तु नमामि मृडमुक्तये एकाक्षरं त्वेकदन्तं एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि मृडमुक्तये शुक्लांबरधरं शुक्लवर्णं शुक्लगंधानुलेपनं शुक्ल सर्वशुक्लमयं देवं नमामि मृडमुक्तये रक्तांबरं रक्तवर्णं रक्तांगानुलेपनं रक्त पुष्पैः पूज्यमानं नमामि मृडमुक्तये कृष्णांबरं कृष्णं वर्णं कृष्णांगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृडमुक्तये पीतांबरं पीतवर्णं पीतगंधानुलेपनं पीतपुष्पैः महापूज्यं नमामि मृडमुक्तये सर्वात्मकं सर्ववर्णं सर्वगंधानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृडमुक्तये एतद्ऋणहरं स्तोत्रं त्रिशन्दं य पठेन्नर षडमारभ्यन्तरे तस्य ऋणच्छेदेन संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनिं भवेत् ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृडमुक्तये महागणपति वंदे महासेतुं महाबलम् एकमेवा द्वितीयं तु नमामि मृडमुक्तये एकाक्षरं त्वेकदन्तं एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि मृडमुक्तये शुक्लांबरं शुक्लांबरं शुक्लवर्णं शुक्लगंधानुलेपनं सर्वशुक्लमयं देवं नमामि मृडमुक्तये रक्तांबरं रक्तवर्णं रक्तगंधानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृडमुक्तये कृष्णांबरं कृष्णवर्णं कृष्णगंधानुलेपनं कृष्णयज्ञोपवीतं
च नमामि मृणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि मृणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि मृणमुक्तये एदरणं हरं स्तोत्रं त्रिशन्दं य पठेन्नर षड्माषभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि मृणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि मृणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि मृणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि मृणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये एतहरणं स्तोहरं स्तोत्रं त्रिशन्धं य पठेन्नर षड्भाषभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तये एकाक्षरं त्वदेदन्तं मेकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि मृणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं शुक्ल सर्वशुक्लमयं देवं नमामि मृणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि मृणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये एतदऋणं हरं स्तोत्रं त्रिशन्धं य पठेन्नर षड्भाषभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्ते एकाक्षरं त्वदेतं मेकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि मृणमुक्ते शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि मृणमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्ते सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्ते एतऋणं हरं स्तोत्रं त्रिशन्दं य पठेन्नर षडमाशाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्ते महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्ते एकाक्षरं त्वदेदन्तं मेकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि मृणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये एत ऋणं हरं स्तोत्रं त्रिशन्दं य पठेन्नर षडमाशाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्ते महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्ते एकाक्षरं त्वदेदन्तं मेकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि मृणमुक्ते शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि मृणमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्ते सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्ते एत ऋणं हरं स्तोत्रं त्रिशन्दं य पठेन्नर षडभाषभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं
सरळक्षरं कृपासिन्धुं नमामि मृणमुक्ते महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्ते एकाक्षरं त्वदेदन्तम् एकं ब्रह्मासनातनं महाविघ्नं हरं देवं मृणं नमामि मृणमुक्ते शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्तये पीतांबरम पीतवर्णम पीतगंधानुलेपनम पीतपुष्पैः पूज्यमानम नमामि मृणमुक्ते सर्वात्मकम सर्ववर्णम सर्वगंधानुलेपनम सर्वपुष्पैः पूज्यमानम नमामि मृणमुक्ते एतरिणम हरम स्तोत्रम त्रिशन्धम यपठेन्नर षडमाशाभ्यंतरम तस्य ऋणम छेदो न संशय सहस्रदशकम कृत्वा ऋणमुक्तो धनी भवेत्। ओम स्मरामि देवदेवेशं वक्रतुंडं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि मृणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तये रक्ताम्बरं रक्तवर्णं गन्धगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्व पुष्पै पूज्यमानं नमामि मृणमुक्ते एतरिणं हरं स्तोत्रं त्रिशतं यपठेन्नर षडमाशाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ओं स्मरामि देवदेवेशं रक्ततुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्ते महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तये एकाक्षरं त्वदेदन्तम् एकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि मृणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्ते सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्ते एतरिणं हरं स्तोत्रं त्रिशन्दं यपठेन्नर षडभाषाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ओं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्ते महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्ते एकाक्षरं त्वदेकदन्तम् एकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि मृणमुक्ते शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये रक्तकृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये एतरिणं हरं स्तोत्रं त्रिशतं यपठेन्नर षडमाशाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ओं स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धौ नमामि मृणमुक्ते महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्ते एकाक्षरं त्वदेदन्तम् एकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि मृणमुक्ते शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्ते सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्ते एतदृणं हरं स्तोत्रं त्रिशन्दं यपठेन्नर षडभाषाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ओं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्ते महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्ते एकाक्षरं त्वेकदन्तं मेकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि मृणमुक्ते शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं
नमामि मृणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये एतऋणं हरं स्तोत्रं त्रिशन्दं यपठेन्नर षडं माषाभ्यन्तरे तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ओम स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धौ नमामि मृणमुक्ते महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्ते एकाक्षरं त्वैकदन्तम् एकं ब्रह्मासनाथनं महाविघ्नहरं देवं नमामि मृणमुक्ते शुक्लाम्बरदरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्ते सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये एतऋणं हरं स्तोत्रं त्रिशन्धं व्यपठेन्नर षडं माषाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि मृणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तये एकाक्षरं त्वदेतम् एकं ब्रह्मासनाथनं महाविघ्नं हरं देवं नमामि मृणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनम् सर्वशुक्लमयं देवं नमामि मृणमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्ते सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्ते एतद्ऋणं हरं स्तोत्रं त्रिशन्दं यपठेन्नर षडमाशम्भ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि मृणमुक्ते महागणपति वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्ते एकाक्षरं त्वदेदन्तम् एकं ब्रह्मासनाथनं महाविघ्नं हरं देवं नमामि मृणमुक्ते शुक्लां वरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्ते सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्ते एतत् ऋणं हरं स्तोत्रं त्रिशन्दं यपठेन्नर षडमाशम्भ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् स्मरामि देवदेवेश वक्रतुण्ड महाबलम् षडक्षरं कृपासिन्धो नमामि मृणमुक्ते महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्ते एकाक्षरं त्वदेदन्तम् एकं ब्रह्मासनाथनं महाविघ्नं हरं देवं नमामि मृणमुक्ते शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्ते सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्ते एतऋणं हरं स्तोत्रं त्रिशन्दं यपठेन्नर षडमाशम्भ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रः दशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्ते महागणपतिं वन्दे महासेतु महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्ते एकाक्षरं त्वदेदन्तम् एकं ब्रह्मासनाथनं महाविघ्नं हरं देवं नमामि मृणमुक्तये शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं यकृष्णयज्ञोपवीतं च नमामि मृणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये एतद्ऋणं हरं स्तोत्रं त्रिशन्दं यपठेन्नर षडमाशम्भ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेश
वक्रतुंड महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्तयेत् महागणपतिं वन्दे महासेतुं महाबलं एकमेवा द्वितीयं तु नमामि मृणमुक्तयेत् एकाक्षरं त्वेकदन्तं एकं ब्रह्मा सनातनं महाविघ्नं हरं देवं नमामि मृणमुक्तयेत् शुक्लांवरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तयेत् रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तयेत् कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि मृणमुक्तयेत् पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तयेत् सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तयेत् एतद्धृणं हरस्त हरं स्तोत्रं त्रिशद्धं य पठेन्नर षडमाशम्भ्यन्तरं तस्य मृणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि मृणमुक्तयेत् महागणपति मन्दे महासेतुं महाबलम् एकमेवा द्वितीयं तु नमामि मृणमुक्तयेत् एकाक्षरं त्वेकदन्तं मेकं ब्रह्मा सनातनं महाविघ्नं हरं देवं नमामि मृणमुक्तयेत् शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तयेत् रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तयेत् कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि मृणमुक्तयेत् पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तयेत् सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तयेत् एतद्धृणं हरं स्तोत्रम् त्रिशब्दं य पठेन्नर षडवाशम्भ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि मृणमुक्तयेत् महागणपतिं वन्दे महासेतुं महाबलम् एकमेवा द्वितीयं तु नमामि मृणमुक्तयेत् एकाक्षरं त्वेकदन्तं एकं ब्रह्मा ब्रह्मा सनातनं महाविघ्नं हरं देवं नमामि मृणमुक्तयेत् शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तयेत् रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तयेत् कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि मृणमुक्तयेत् पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तयेत् सर्वात्मकं सर्ववर्णं सर्वगन्धानु लेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तयेत् एतदृणं हरं स्तोत्रं त्रिशब्दं य पठेन्नर षडमाशम्भ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेशं वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्तयेत् महागणपति वन्दे महासेतुं महाबलम् एकमेवा द्वितीयं तु नमामि मृणमुक्तयेत् एकाक्षरं त्वेकदन्तम् एकं ब्रह्मा सनातनं महाविघ्नं हरं देवं नमामि मृणमुक्तयेत् शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तयेत् रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तयेत् कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि मृणमुक्तयेत् पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तयेत् सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तयेत् एतत् ऋणं हरं स्तोत्रं त्रिशब्दं य पठेन्नर षडवाशम्भ्यन्तरं तस्य मृणं छेदो न संशय सहस्रदशकम् कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरे देवदेवेश वक्रतुण्ड महाबलं त्रिलक्षणं कृपासिन्धुं नमामि ऋणमुक्तयेत् महागणपति वन्दे महासुते महाबलम् एकमेवा द्वितीयं तु नमामि ऋणमुक्तयेत् एकाक्षरं द्वैतम् एकं ब्रह्मा सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तयेत् शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः महापूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतदर्णं हरं स्तोत्रं त्रिशन्नं य पठेन्नर षडमाशम्भ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्
ओम स्मरान देवी देवेश वक्रतुंड महाबलम षडक्षरं कृपासिंधु नमामीरण मुक्तये महागणपतिम वंदे महासुतं महाबलम एकमेकवाद्वितीयं तु नमामीरण मुक्तये एकाक्षरं त्वेकदन्तं एकं ब्रह्मा सनातनं महाविक्रमहरं देवं नमामीरण मुक्तये शुक्लामृतं शुक्लवर्णं शुक्लगन्धान लेपनं सर्वशुक्लमयं देवं नमामीरण मुक्तये रक्तामरं रक्तवर्णं गन्धान लेपनं रक्तपुष्पैः पूज्यमानं नमामीरण मुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णारेखनो भैतं च नमामीरण मुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पुष्प पीतपुष्प पूज्यमानं नमामीरण मुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामीरण मुक्तये एतरण एतत् ऋणं हरं स्तोत्रं त्रिशन्दं य पठेन्नर षडभाषन्तरं तस्य ऋणछेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देव देवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये ॐ महागणपति वन्दे महासुतं महाबलं एकमेकवाद्वितीयं तु नमामि ऋणमुक्तये स एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लामृतं शुक्लवर्णं सुक्तगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्तामरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णामरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतरणं स्तोत्रं त्रिशन्दं य पठेन्नर षडभाषं निद्रं तस्य नृणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ओम स्मरामि देव देवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये महागणपति वन्दे महासुते महाबलं एकमेकवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये रक्ताम्बरं सुखदवर्णं सुखदगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतरणं स्तोत्रं त्रिशन्दं य पठेन्नर षडभाषन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तं धनी भवेत्। ओम स्मरामि देव देवेश महाकृतुण्ड महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये महागणपति वन्दे महासुते महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदेदन्तम् एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लामृतं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतवसये पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतरणं स्तोत्रं त्रिशन्दं य पठेन्नर षडमाशम्भ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। स्मरामि देव देवेश महावक्रतुण्ड महाबल षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये महागणपति वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञो पवितं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतरणं हरं स्तोत्रं त्रिशन्दं य पठेन्नर षडमाशाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ओं स्मरामि देव देवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये महागणपति वन्दे महासुते महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदेदन्तम् एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं शुक्ल सर्वशुक्लमयं देवे नमामि ऋणमुक्तये शुक्लाम्बरं रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्य
पूज्यमानं नमामि निर्मुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि निर्मुक्तये एतदृणं ह्ररं स्तोत्रं त्रिशन्दं य पठेन्नर षडमाशम्भ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि निर्मुक्तये महागणपतिस्तोत्रम् महागणपति वंदे महासेतु महाबलम एकमेवा द्वितीयं तु नमामि ऋणमुक्ते एकाक्षरं त्वदेदंतं मेकं ब्रह्मा सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्ते शुक्लाम्रतं शुक्लपदं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्ते रक्तामरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पं पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतदृणं स्तोत्रं त्रिशन्दं य पठेन्नर षडभाषम्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि ऋणमुक्तये महागणपति वन्दे महासुते महाबलम् एकमेवा द्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदेकदन्तम् एकं ब्रह्मा सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतदृणं ह्रस्तोत्रं त्रिशन्दं य पठेन्नर षडमाशम्भ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि ऋणमुक्तये महागणपते वन्दे महासुते महाबलम् एकमेवा द्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदेदन्तम् एकं ब्रह्मा सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये एतदृणं स्तोत्रं त्रिशन्दं य पठेन्नर षडभाषम्भ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि ऋणमुक्तये महागणपति वन्दे महासुते महाबलम् एकमेवा द्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदेदन्तम् एकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये एतदृणं स्तोत्रं य पठेन्नर षडभाषम्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेश स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि ऋणमुक्तये महागणपति वन्दे महासुते महाबलम् एकमेवा द्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकं दन्तम् एकं ब्रह्मा सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्रतं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवी नमामि ऋणमुक्तये शुक्लाम्रतं रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये एतदृणं स्तोत्रं त्रिशन्दं य पठेन्नर षडमाशम्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवदेवेश महाबलम् वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि ऋणमुक्तये महागणपति वन्दे महासुते महाबलम् एकमेवा द्वितीयं तु नमामि ऋणमुक्तये देवाक्षरं त्वदेदन्तम् एकं ब्रह्मा सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्रतं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि
ఇరణముక్తయ త్రితామరం పీతవర్ణం పీతగంధానులేపనం పీతపుష్పై పూజ్యమానం నమామి ఇరణముక్తయ సర్వాత్మకం సర్వవర్ణం సర్వగంధానులేపనం సర్వపుష్పై పూజ్యమానం నమామి ఇరణముక్తయ ఏతరణం హరణం స్తోత్రం త్రిషందం యపఠేన షడమాశంభ్యంతరం తస్య ఋణం ఛేదోన్ సంశయ సహస్రదశకం కృత్వాతు ఋణముక్తో ధనీ భవేత్. ఓం స్మరామి దేవదేవ స భక్తదుండ మహాబలం షడక్షరం కృపాసింధు నమామి ఋణముక్తయ మహాగణపతి వందే మహాసుదయ మహాబలం ఏకమగ్రదీయం తు నమామి ఋణముక్తయ దిగవక్షరం త్వదేదికం బ్రహ్మా సనతనాదనం మహావిఘ్నం హరం దేవం నమాయణముక్తయ శుక్లాంబరం శుక్లవరం శుక్తగంధానులేపనం సర్వశుక్లమయం దేవం నమాయణముక్తయ రక్తాంబరం రక్తవర్ణం రక్తగంధానులేపనం రక్తపుష్పై పూజ్యమానం నమాయణముక్తయ కృష్ణాంబరం కృష్ణవర్ణం కృష్ణగంధానులేపనం కృష్ణయజ్ఞోపేతం చ నమాయణముక్తయ పీతాంబరం పీతవర్ణం పీతగంధానులేపనం పుష్ప పీతపుష్పై పూజ్యమానం నమాయణముక్తయ సర్వాత్మకం సర్వవర్ణం సర్వగంధానులేపనం సర్వపుష్పై పూజ్యమానం నమాయణముక్తయ ఏతరణం స్తోత్రం స్తోత్రం యపడే నర షడమాశంభ్యంతర దశ ఋణం ఛేదోన్న సంశయ సత్రదశకం కృత్వాతు ఋణముక్తో ధని భవేత్. ఓం స్మరామి దేవదేవ సవకృతుండ మహాబలం షడక్షరం కృపాసింధు నమామి ఋణముక్తయే మహాగణపతి వందే మహాసుతే మహాబలం ఏకమేవాద్వితీయం తు నమామి ఋణముక్తయే ఏకాక్షరం తుదంతికం బ్రహ్మణా సంత సనాతనం మహావిఘ్నహనం దేవం నమామి ఋణముక్తయే శుక్లాంబరం శుక్లవర్ణం శుక్ శుక్లగంధానులేపనం సర్వశుక్లమం దేవం నమామి ఋణముక్తయే రక్తాంబరం రక్తవర్ణం గంధానులేపనం రక్తపుష్పై పూజ్యమానం నమామి ఋణముక్తయే కృష్ణాంబరం కృష్ణవర్ణం కృష్ణగంధానులేపనం కృష్ణయజ్ఞోపేతం చ నమామి ఋణముక్తయే పీతాంబరం పీతవర్ణం పీతగంధానులేపనం పీత పుష్పై పూజ్యమానం నమామి ఋణముక్తయే సర్వాత్మకం సర్వవర్ణం సర్వగంధానులేపనం సర్వపుష్పై పూజ్యమానం నమామి ఋణముక్తయే ఏతదరణం స్తోత్రం త్రిషందం యపఠేన్నర షడమాశంభ్యంతరం తస్య ఋణం ఛేదోన్ సంశయ సహస్రదశకం కృత్వా ఋణముక్తో ధనీ భవేత్. ఓం స్మరామి దేవదేవేశ వక్రతుండ మహాబలం షడక్షరం కృపాసింధు నమామి ఋణముక్తయే మహాగణపతి వందే మహాసుతే మహాబలం ఏకమేవాద్వితీయం తు నమామి ఋణముక్తయే ఏకాక్షరం తదేకం మేకం బ్రహ్మా సనాతనం మహావిఘ్నం హరం దేవం నమామి ఋణముక్తయే శుక్లాంబరధరం శుక్లవర్ణం శుక్లగంధానులేపనం సర్వశుక్లమయం దేవం నమామి ఋణముక్తయే రక్తాంబరం రక్తవర్ణం రక్తగంధానులేపనం రక్తపుష్పై పూజ్యమానం నమామి ఋణముక్తయే కృష్ణాంబరం కృష్ణవర్ణం కృష్ణగంధానులేపనం కృష్ణయజ్ఞోపేతం చ నమామి ఋణముక్తయే పీతాంబరం పీతవర్ణం పీతగంధానులేపనం పీతపుష్పై పూజ్యమానం నమామి ఋణముక్తయే సర్వాత్మకం సర్వవర్ణం సర్వగంధానులేపనం సర్వసూక్ పూజ్యమానం నమామి ఋణముక్తయే ఏతరణం స్తోత్రం త్రిషందం యపఠేన్నర షడమాశంభ్యంతరం దశ ఋణం ఛేదోన్న సంశయ సహస్రదశకం కృత్వా ఋణముక్తో ధని భవేత్. ఓం స్మరామి దేవదేవి సర్వ వక్రతుండ మహాబలం షడక్షరం కృపాసింధు నమామి ఋణముక్తయే మహాగణపతి వందే మహాసేతుం మహాబలం ఏకమేవా ద్వితీయం తు నమామి ఋణముక్తయే ఏకాక్షరం ఏకాక్షరం త్వమే త్వకే దంతం ఏకం బ్రహ్మ సనాతనం మహావిఘ్నం హరం దేవం నమామి ఋణముక్తయే శుక్లాంబరం శుక్లవర్ణం శుక్లగంధానులేపనం సర్వశుక్లమయం దేవం నమామి ఋణముక్తయే రక్తాంబరం రక్తవర్ణం రక్తగంధానులేపనం రక్తపుష్పై పూజ్యమానం నమామి ఋణముక్తయే రక్తాంబరం కృష్ణవర్ణం కృష్ణగంధానులేపనం కృష్ణయజ్ఞోపేతం చ నమామి ఋణముక్తయే పీతాంబరం పీతవర్ణం పీతగంధానులేపనం పీతపుష్పై పూజ్యమానం నమామి ఋణముక్తయే సర్వాత్మకం సర్వవర్ణం సర్వగంధానులేపనం సర్వపుష్పై పూజ్యమానం నమామి ఋణముక్తయే ఏతదరణం స్తోత్రం త్రిషందం యపఠేన్నర షడమాశంభ్యంతరం తస్య ఋణం ఛేదోన్న సంశయ సహస్రదశకం కృత్వా ఋణముక్తో ధనీ భవేత్. ఓం స్మరామి దేవదేవేశ వక్రతుండ వక్రతుండ మహాబలం షడక్షరం కృపాసింధు నమామి ఋణముక్తే మహాగణపతిం వందే మహాసుతే సేతుం మహాబలం ఏకమేవా ద్వితీయం తు నమామి ఋణముక్తే ఏకాక్షరం తుదే దంతం మేకం బ్రహ్మా సనాతనం విఘ్నహరం దేవం నమామి ఋణముక్తే శుక్లాంబరం శుక్లవర్ణం శుక్లగంధానులేపనం సర్వశుక్లమయం దేవ నమామి ఋణముక్తే రక్తాంబరం రక్తవర్ణం రక్తగంధానులేపనం రక్తపుష్పై పూజ్యమానం నమామి ఋణముక్తే కృష్ణాంబరం కృష్ణవర్ణం కృష్ణగంధానులేపనం కృష్ణయజ్ఞోపేతం చ నమామి ఋణముక్తయే పీతాంబరం పీతవర్ణం పీతగంధానులేపనం పీతపుష్పై పూజ్యమానం నమామి ఋణముక్తయే సర్వాత్మకం సర్వవర్ణం సర్వగంధానులేపనం సర్వపుష్పై పూజ్యమానం నమామి ఋణముక్తయే ఏతరణం ఋణం హరం స్తోత్రం త్రిషందం యపఠేన్నర షడమాశంభ్యంతరం దశ ఋణం ఛేదోన్న సంశయ సహస్రదశకం కృత్వాతు ఋణముక్తో ధని భవేత్. ఓం స్మరామి దేవదేవేశ వక్రతుండ మహాబలం షడక్షరం కృపాసింధు నమామి ఋణముక్తయే మహాగణపతి స్తోత్రం మహాగణపతి వందే మహాసుతం మహాసురం మహాబలం ఏకమేవాద్వితీయం తు నమామి ఋణముక్తయే ఏకాక్షరం ద్వైతం ఏకం బ్రహ్మా సనాతనం మహావిఘ్నం హరం దేవం నమామి ఋణముక్తయే శుక్లాంబరం శుక్లవర్ణం శుక్లగంధానులేపనం సర్వశుక్లమయం దేవం నమామి ఋణముక్తయే రక్తాంబరం రక్తవర్ణం రక్తగంధానులేపనం రక్తపుష్పై పూజ్యమానం నమామి ఋణముక్తయే కృష్ణాంబరం కృష్ణవర్ణం కృష్ణగంధానులేపనం కృష్ణయజ్ఞోపేతం చ నమామి పీతాంబరం పీతవర్ణం పీతగంధానులేపనం పీతపుష్పై పూజ్యమానం నమామి ఋణముక్తయే సర్వాత్మకం సర్వవర్ణం సర్వగంధానులేపనం సర్వపుష్ప పూజ్యమానం నమామి ఋణముక్తయే హరణం స్తోత్రం త్రిషందం యపఠేన సడభాషంభ్యంతరం తస్య ఋణం ఛేదోన్న సంశయ సహస్రదశకం కృత్వా ఋణముక్తో ధని భవేత్.
ओम स्मरामि देव देव सर्वकर्तुंड महाबलम सर्वज्ञं कृपा सिंधु नमामि ऋण मुक्तये महागणपते वंदे महासुते महाबलम महाएकम एकाद्वितीयं तु नमामि ऋण मुक्तये एकाक्षरमदेकम एकं ब्रह्माजनातन महाविघ्नहरं देवं नमामि ऋण मुक्तये शुक्लामरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋण मुक्तये रक्तामरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋण मुक्तये कृष्णामरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णायग्नोपेतं च नमामि ऋण मुक्तये पीतांबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋण मुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं पूज्यमानं नमामि ऋण मुक्तये इतरधरणं स्तोत्रं त्रिशतं जपेन सर्वासं इन्द्रदश ऋणं चेतोन् संशयः सहस्रदशं कृत्वा तु ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देव देव सर्वकर्तुंड महाबलं सर्वज्ञं कृपा सिन्धु नमामि ऋण मुक्तये महागणपति स्तोत्रं सेतु महाबलं एकाद्वितीयं तु नमामि ऋण मुक्तये एकाक्षरं एकं ब्रह्मासनातनं महाविघ्नहरं देवं नमामि ऋण मुक्तये शुक्लामृतं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋण मुक्तये रक्तामरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋण मुक्तये कृष्णामरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋण मुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पुष्पैः पूज्यमानं नमामि ऋण मुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋण मुक्तये एतदेरणं स्तोत्रं त्रिशन्दैव प्रतिदिनं षडमासभ्यन्तरं दश ऋणं छेदोन् संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देव देव सर्वक्रतुण्ड महाबलं सर्वज्ञं कृपा सिन्धु नमामि ऋण मुक्तये महागणपते वंदे महासुते महाबलं एकमद्वितीयं तु नमामि ऋण मुक्तये एकाक्षरं त्वदेकं मेकं ब्रह्मासनातन विघ्नहरं देव ऋण मुक्तये शुक्लामृतं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋण मुक्तये रक्तामरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋण मुक्तये कृष्णामलं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋण मुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋण मुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋण मुक्तये एतदन्नं स्तोत्रं त्रिशन्दं यपठेन षडभाषभ्यन्तरं दश ऋणं चेतुं संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देव देव स वक्रतुण्ड वक्रतुण्ड महाबलं षडक्षरं कृपा सिन्धु नमामि ऋण मुक्तये महागणपति वन्दे महासते महाबलं एकमेकाद्वितीयं तु नमामि ऋण मुक्तये एकाक्षरं तु देदेकं एकं सनातनं महाविघ्नहरं देवं नमामि ऋण मुक्तये शुक्लामरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋण मुक्तये रक्तामरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋण मुक्तये कृष्णामरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋण मुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतवर्णं पूज्यमानं नमामि ऋण मुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋण मुक्तये एतदरणं स्तोत्रं त्रिशन्दं यपठेन षडभाषभ्यन्तरं दश ऋणं चेतोन् संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत्। स्मरामि देव देव स महावक्रतुण्ड महाबलं षडक्षरं कृपा सिन्धु नमामि ऋण मुक्तये महागणपति वन्दे महासुते महाबलं एकमेवाद्वितीयं तु नमामि ऋण मुक्तये एकाक्षरं त्वेकं दन्तम् एकं ब्रह्मसनातनं महाविघ्नं हरं देवं नमामि ऋण मुक्तये शुक्लामृतं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋण मुक्तये रक्तामरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋण मुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋण मुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋण मुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋण मुक्तये एतदरणं स्तहरं स्तोत्रं त्रिशन्दं यपठेन षडभाषभ्यन्तरं दश ऋणं छेदोन् संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देव देव स वक्रतुण्ड महाबलं षडक्षरं कृपा सिन्धु नमामि ऋण मुक्तये महागणपतिं वन्दे महासेतुं महाबलं एकमेवाद्वितीयं तु नमामि ऋण मुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि ऋण मुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋण मुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋण मुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋण मुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋण मुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋण मुक्तये एतदम् स्तोत्रं त्रिशन्दं यपठेन्न षडभाषभ्यन्तरं दश ऋणं चेतोन् संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देव देवेश वक्रतुण्ड महाबलं षडक्षरं कृपा सिन्धु नमामि ऋण मुक्तये महागणपति वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋण मुक्तये एताक्षरं त्वेकदन्तम् एकं ब्रह्मासनातनं
महाविघ्नं हरं देवं नमामि नृणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि नृणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि नृणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयुग्मोपहितं च नमामि नृणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि नृणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि नृणमुक्तये एतदर्हणं स्तोत्रं त्रिशन्दं यपठेन्नर षडमाशम्भ्यन्तरं तस्य ऋणं चेतोन्सत्य सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत्। ओं स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये महागणपति वन्दे महासेतु महाबलं एकमेवा द्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदेदन्तं मेकं ब्रह्मा सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये रुक्तां शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्ध ननुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतहरणं एतं ऋणं हरं स्तोत्रं त्रिशन्दं य पठेन्नर षडमाशम्भ्यन्तरं तस्य ऋणच्छेदोन्सन्धय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत्। ओं स्मरामि देवदेवेश वक्रतुण्ड महाबल षडक्षरं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये महागणपति वन्दे महासेतु महाबलम् एकमेवा द्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदेदन्तं मेकं ब्रह्मा सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बलं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतहरणं स्तोत्रं त्रिशन्दं य पठेन्नर षडमाशम्भ्यन्तरं तस्य ऋणं चेतोन्सन्धय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत्। ओं स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये महागणपते वन्दे महासेतु महाबलम् एकमेव द्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं तदेकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये एतदर्हणं हरं स्तोत्रं त्रिशन्दं यपठेन रसमाशम्भ्यन्तरं दश ऋणचोदय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत्। ओं स्मरामि देवदेवेश स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये महागणपते वन्दे महासुते महाबलम् एकमेवा द्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदेकम् एकं ब्रह्मा सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये एतदर्हणं स्तोत्रं त्रिशन्दं य पठेन्न षडमाशम्भ्यन्तरं तस्य ऋणं चेतोन्संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत्। स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये महागणपते वन्दे महासेतु महाबलम् एकमेवा द्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदेदन्तम् एकं ब्रह्मा सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्तामरणं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतहरणं स्तोत्रं त्रिशन्दं यपठेन्नर षडभाषम्भ्यन्तरं तस्य ऋणं चेतोन्सन्धय सहस्रदशकं तदो कृत्वा ऋणमुक्तो धनी भवेत्। ॐ महः स्मरामि देवदेवेश
ವಕ್ರತುಂಡ ಮಹಾಬಲಂ ಸಡಕ್ಷಣಂ ಕೃಪಾಸಿಂಧು ನಮಾಮಿರುಣ ಮುಕ್ತೇ ಮಹಾಗಣಪತಿ ವಂದೇ ಮಹಾಸೇತು ಮಹಾಬಲಂ ಏಕಮೇವಾ ದ್ವಿತೀಯಂ ತು ನಮಾಮಿರುಣ ಮುಕ್ತೇ ಏಕಾಕ್ಷರಂ ದೇಕಂ ಬ್ರಹ್ಮಣಂ ಸನಾತನಂ ಮಹಾವಿಘ್ನಂ ಹರಂ ದೇವಂ ನಮಾಮಿರುಣ ಮುಕ್ತೇ ಶುಕ್ಲಾಮೃತಂ ಶುಕ್ಲವನಂ ಶುಕ್ಲಗಂಧಾನುಲೇಪನಂ ಸರ್ವಶುಕ್ಲಮಯಂ ದೇವಂ ನಮಾಮಿರುಣ ಮುಕ್ತೇ ರಕ್ತಾಂಬರಂ ರಕ್ತವರ್ಣಂ ಗಂಧಗಂಧಾನುಲೇಪನಂ ರಕ್ತಪುಷ್ಪೈಃ ಪೂಜ್ಯಮಾನಂ ನಮಾಮಿರುಣ ಮುಕ್ತೇ ಕೃಷ್ಣಾಂಬರಂ ಕೃಷ್ಣವರ್ಣಂ ಕೃಷ್ಣಗಂಧಾನುಲೇಪನಂ ಕೃಷ್ಣಯಜ್ಞೋಪಹಿತಂ ಚ ನಮಾಮಿರುಣ ಮುಕ್ತೇ ಪೀತಾಂಬರಂ ಪೀತವರ್ಣಂ ಪೀತಗಂಧಾನುಲೇಪನಂ ಪುಷ್ಪೈಃ ಪೂಜ್ಯಮಾನಂ ನಮಾಮಿರುಣ ಮುಕ್ತೇ ಸರ್ವಾತ್ಮಕಂ ಸರ್ವವರ್ಣಂ ಸರ್ವಗಂಧಾನುಲೇಪನಂ ಸರ್ವಪುಷ್ಪ ಪೂಜ್ಯಮಾನ ಮಾಮಿರುಣ ಮುಕ್ತೇ ಏತದ ಋಣಂ ಹರಂ ಸ್ತೋತ್ರಂ ತ್ರಿಶತಂ ಯಪಠೇ ನರ ಷಡವಾಶಂಭ್ಯಂತರಂ ತಸ್ಯ ಋಣಂ ಛೇದೋ ನ ಸಂಶಯ ಸಹಸ್ರದಶಕಂ ಕೃತ್ವಾ ತು ಋಣ ಮುಕ್ತೋ ಧನೀ ಭವೇತ್. ಓಂ ಸ್ಮರಾಮಿ ದೇವ ದೇವೇಶ ವಕ್ರತುಂಡ ಮಹಾಬಲಂ ಸರ್ವಜ್ಞಂ ಕೃಪಾಸಿಂಧು ಋಣಮುಕ್ತ ಮಹಾಬಲೆ ಮಹಾಗಣಪತಿ ವಂದೇ ಮಹಾಸೇತು ಮಹಾಬಲಂ ಏಕಮೇವಾ ದ್ವಿತೀಯಂ ಏಕಮೇವಾ. ಓಂ ಸ್ಮರಾಮಿ ದೇವ ದೇವೇಶ ಮಹಾವಕ್ರತುಂಡ ಮಹಾಬಲಂ ಸಡಕ್ಷಣಂ ಕೃಪಾಸಿಂಧು ನಮಾಮಿರುಣ ಮುಕ್ತೈ ಮಹಾಗಣಪತಿ ವಂದೇ ಮಹಾಸೇತು ಮಹಾಬಲಂ ಏಕಮೇವಾ ದ್ವಿತೀಯಂ ತು ನಮಾಮಿರುಣ ಮುಕ್ತೈ ಏಕಾಕ್ಷರಂ ದೇಕಂ ಮೇಕಂ ಬ್ರಹ್ಮ ಸನಾತನಂ ಮಹಾವಿಘ್ನಂ ಹರಂ ದೇವಂ ನಮಾಮಿರುಣ ಮುಕ್ತೈ ಶುಕ್ಲಾಮಲಂ ಶುಕ್ಲವರ್ಣಂ ರಕ್ತಗಂಧಾನುಲಿಪ್ತಾಂ ಸರ್ವಶುಕ್ಲಮಯಂ ದೇವಂ ನಮಾಮಿರುಣ ಮುಕ್ತೈ ರಕ್ತಾಮರಂ ರಕ್ತವರ್ಣಾಂ ರಕ್ತಗಂಧಾನುಲೇಪನಂ ರಕ್ತಪುಷ್ಪೈ ಪೂಜ್ಯಮಾನಂ ನಮಾಮಿ ಋಣಮುಕ್ತೈ ಕೃಷ್ಣಾಂಬರಂ ಕೃಷ್ಣವರ್ಣಂ ಕೃಷ್ಣಗಂಧಾನುಲೇಪನಂ ಕೃಷ್ಣಯಜ್ಞೋಪಹಿತಂ ಚ ನಮಾಮಿ ಋಣಮುಕ್ತೈ ಪೀತಾಂಬರಂ ಪೀತವರ್ಣಂ ಪೀತಗಂಧಾನುಲೇಪನಂ ಪೀತಪುಷ್ಪೈ ಪೂಜ್ಯಮಾನಂ ನಮಾಮಿ ಋಣಮುಕ್ತೈ ಸರ್ವಾತ್ಮಕಂ ಸರ್ವಣಾಂ ಸರ್ವಗಂಧಾನುಲೇಪನಂ ಸರ್ವಪುಷ್ಪೈ ಪೂಜ್ಯಮಾನಂ ನಮಾಮಿ ಋಣಮುಕ್ತೈ ಏತ ಋಣಂ ಹರಂ ಸ್ತೋತ್ರಂ ತ್ರಿಶಂದಂ ಯಪಡೆ ನರ ಸರ್ವಾಶಂಭ್ಯಂತರಂ ದಶ ಋಣಂ ಚೇತೋ ನ ಸಂಶಯ ಸಹಸ್ರದಶಕಂ ಕೃತ್ವಾ ತು ಋಣಮುಕ್ತೋ ಧನೀ ಭವೇತ್. ಓಂ ಸ್ಮರಾಮಿ ದೇವ ದೇವೇಶ ವಕ್ರತುಂಡ ಮಹಾಬಲಂ ಸಡಕ್ಷರಂ ಕೃಪಾಸಿಂಧು ನಮಾಮಿ ಋಣಮುಕ್ತೈ ಮಹಾಗಣಪತಿ ವಂದೇ ಮಹಾಸೇತು ಮಹಾಬಲಂ ಏಕಮೇಕವಾ ದ್ವಿತೀಯಂ ತು ನಮಾಮಿ ಋಣಮುಕ್ತೈ ಏಕಾಕ್ಷರಂ ತ್ವಮೇತಕಂ ಏಕಂ ಬ್ರಹ್ಮಸನಾತನ ಮಹಾವಿಘ್ನಂ ಮಹಾವಿಘ್ನಂ ಹರಂ ದೇವಂ ನಮಾಮಿರುಣ ಮುಕ್ತೈ ಶುಕ್ಲಾಮೃತಂ ಶುಕ್ಲವರ್ಣಂ ಶುಕ್ಲಗಂಧಾನುಲೇಪನಂ ಶುಕ್ಲ ಸರ್ವಶುಕ್ಲಮಯಂ ದೇವಂ ನಮಾಮಿರುಣ ಮುಕ್ತೈ ಶುಕ್ಲಾಮರಂ ರಕ್ತಾಂಬರಂ ರಕ್ತವರ್ಣಂ ರಕ್ತಗಂಧಾನುಲೇಪನಂ ರಕ್ತಪುಷ್ಪೈ ಪೂಜ್ಯಮಾನಂ ನಮಾಮಿರುಣ ಮುಕ್ತೈ ಕೃಷ್ಣಾಂಬರಂ ಕೃಷ್ಣವರ್ಣಂ ಕೃಷ್ಣಗಂಧಾನುಲೇಪನಂ ಕೃಷ್ಣಯಜ್ಞೋಪಹಿತಂ ಚ ನಮಾಮಿರುಣ ಮುಕ್ತೈ ಪೀತಾಂಬರಂ ಪೀತವರ್ಣಂ ವೀತಗಂಧಾನುಲೇಪನಂ ವೀತಪುಷ್ಪೈಃ ಪೂಜ್ಯಮಾನಂ ನಮಾಮಿರುಣ ಮುಕ್ತೈ ಸರ್ವಾತ್ಮಕಂ ಸರ್ವವರ್ಣಂ ಸರ್ವಗಂಧಾನುಲೇಪನಂ ಸರ್ವಪುಷ್ಪೈ ಪೂಜ್ಯಮಾನಂ ನಮಾಮಿರುಣ ಮುಕ್ತೈ ಏತರಣಂ ಸ್ತೋತ್ರಂ ತ್ರಿಶಂದಂ ಯಪಡೆ ನರ ಸರ್ವಾಶಂಭ್ಯಂತರಂ ತಶರಣಂ ಚೇತೋ ನ ಸಂಶಯ ಸಹಸ್ರದಶಕಂ ಕೃತ್ವಾ ತು ಋಣಮುಕ್ತೋ ಧನೀ ಭವೇತ್. ಓಂ ಸ್ಮರಾಮಿ ದೇವ ದೇವೇಶ ವಕ್ರತುಂಡ ಮಹಾಬಲಂ ಸಡಕ್ಷರಂ ಕೃಪಾಸಿಂಧು ನಮಾಮಿರುಣ ಮುಕ್ತೈ ಮಹಾಗಣಪತಿ ವಂದೇ ಮಹಾಸೇತು ಮಹಾಬಲಂ ಏಕಮೇಕವಾ ದ್ವಿತೀಯಂ ತು ನಮಾಮಿರುಣ ಮುಕ್ತೈ ಏಕಾಕ್ಷರಂ ತ್ವಮೇಕದಂ ಬ್ರಹ್ಮಣಾ ಸದಾ ಸನಾತನಂ ಮಹಾವಿಘ್ನಂ ಹರಂ ದೇವಂ ನಮಾಮಿರುಣ ಮುಕ್ತೈ ಶುಕ್ಲಾಮಲಂ ಶುಕ್ಲವರ್ಣಂ ಶುಕ್ಲಗಂಧಾನುಲೇಪನಂ ಸರ್ವಶುಕ್ಲಮಯಂ ದೇವಂ ನಮಾಮಿರುಣ ಮುಕ್ತೈ ರಕ್ತಾಮಲಂ ರಕ್ತವರ್ಣಂ ರಕ್ತಗಂಧಾನುಲೇಪನಂ ರಕ್ತಪುಷ್ಪೈ ಪೂಜ್ಯಮಾನಂ ನಮಾಮಿರುಣ ಮುಕ್ತೈ ಕೃಷ್ಣಾಪರಂ ಕೃಷ್ಣವರ್ಣಂ ಕೃಷ್ಣಗಂಧಾನುಲೇಪನಂ ಕೃಷ್ಣಯಜ್ಞೋಪಹಿತಂ ಚ ನಮಾಮಿರುಣ ಮುಕ್ತೈ ಪೀತಾಂಬರಂ ಪೀತವರ್ಣಂ ಪೀತಗಂಧಾನುಲೇಪನಂ ಪೀತಪುಷ್ಪೈಃ ರಕ್ತಮುಕ್ತೈ ಸರ್ವಾತ್ಮಕಂ ಸರ್ವಣಂ ಸರ್ವಗಂಧಾನುಲೇಪನಂ ಸರ್ವಪುಷ್ಪೈ ಪೂಜ್ಯಮಾನಂ ನಮಾಮಿರುಣ ಮುಕ್ತೈ ಏತತ್ ಋಣಂ ಹರಂ ಸ್ತೋತ್ರಂ ತ್ರಿಶಂದಂ ಯ ಪಠೇ ನರ ಷಡವಾಶಂಭ್ಯಂತರಂ ದಶ ಋಣಂ ಛೇದೋ ನ ಸಂಶಯ ಸಹಸ್ರದಶಕಂ ಕೃತ್ವಾ ತು ಋಣಮುಕ್ತೋ ಧನೀ ಭವೇತ್. ಓಂ ಸ್ಮರಿ ದೇ ಸ್ಮರಾಮಿ ದೇವ ದೇವೇಶ ವಕ್ರತುಂಡ ಮಹಾಬಲಂ ಸಡಕ್ಷರಂ ಕೃಪಾಸಿಂಧು ನಮಾಮಿ ಋಣಮುಕ್ತೈ ಮಹಾಗಣಪತಿ ವಂದೇ ಮಹಾಸುತೆ ಮಹಾಬಲಂ ಏಕಮೇವಾ ದ್ವಿತೀಯಂ ತು ನಮಾಮಿ ಋಣಮುಕ್ತೈ ಏಕಾಮಘ ದಂತಂ ಏಕಂ ಬ್ರಹ್ಮ ಸನಾತನಂ ವಿಘ್ನಹರಂ ಮರಂ ದೇವಂ ನಮಾಮಿ ಋಣಮುಕ್ತೈ ಶುಕ್ಲಾಂಬರಂ ಶುಕ್ಲವರ್ಣಂ ಶುಕ್ಲಗಂಧಾನುಲೇಪನಂ ಸರ್ವಶುಕ್ಲಮಯಂ ದೇವಂ ನಮಾಮಿ ಋಣಮುಕ್ತೈ ರಕ್ತಾಂಬರಂ ರಕ್ತವರ್ಣಂ ರಕ್ತಾಂಗೋನುಲೇಪನಂ ರಕ್ತಪುಷ್ಪೈ ಪೂಜ್ಯಮಾನಂ ನಮಾಮಿ ಋಣಮುಕ್ತೈ ಕೃಷ್ಣಾಂಬರಂ ಕೃಷ್ಣವರ್ಣಂ ಕೃಷ್ಣಗಂಧಾನುಲೇಪನಂ ಕೃಷ್ಣ ಯಜ್ಞೋಪಹಿತಂ ಚ ನಮಾಮಿ ಋಣಮುಕ್ತೈ ಪೀತಾಂಬರಂ ಪೀತವರ್ಣಂ ಪೀತಗಂಧಾನುಲೇಪನಂ ಪೀತಪುಷ್ಪೈ ಪೂಜ್ಯಮಾನಂ ನಮಾಮಿ ಋಣಮುಕ್ತೈ ಸರ್ವಾತ್ಮಕಂ ಸರ್ವವರ್ಣಂ ಸರ್ವಗಂಧಾನುಲೇಪನಂ ಸರ್ವಪುಷ್ಪೈ ಪೂಜ್ಯಮಾನೇ ನಮಾಮಿ ಋಣಮುಕ್ತೈ ಏತಂ ಋಣಂ ಸ್ತೋತ್ರಂ ತ್ರಿಶಂಧಂ ಯ ಪಠೇನ್ನರ ಷಡಮಾಶಂಭ್ಯಂತರಂ ತಸ್ಯ ಋಣಛೇದೋ ನ ಸಂಶಯ ಸಹಸ್ರದಶಕಂ ಕೃತ್ವಾ ಋಣಮುಕ್ತೋ ಮುಕ್ತೋ ಧನೀ ಭವೇತ್. ಓಂ ಸ್ಮರಾಮಿ ದೇವ ದೇವೇಶ ವಕ್ರತುಂಡ ಮಹಾಬಲಂ ಸಡಕ್ಷರಂ ಕೃಪಾಸಿಂಧು ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ ಮಹಾಗಣಪತಿ ವಂದೇ ಮಹಾಸೇತಂ ಮಹಾಬಲಂ ಏಕಮೇವಾ ದ್ವಿತೀಯಂ ತು ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ ಏಕಾಕ್ಷರಂ ತ್ವದೇದಂತಂ ಮೇಕಂ ಬ್ರಹ್ಮ ಸನಾತನಂ ಮಹಾವಿಘ್ನಂ ಹರಂ ದೇವಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ ಶುಕ್ಲಾಂಬರಂ ಶುಕ್ಲವರ್ಣಂ ಸುಕ್ತಗಂಧಾನುಲೇಪನಂ ಸರ್ವಶುಕ್ಲಮಯಂ ದೇವಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ ರಕ್ತಾಂಬರಂ ರಕ್ತವರ್ಣಂ ರಕ್ತಾಂಗನುಲೇಪನಂ ರಕ್ತಪುಷ್ಪೈಃ ಪೂಜ್ಯಮಾನಂ ನಮಾಮಿ ಋಣಮುಕ್ತೈ ಕೃಷ್ಣಾಂಬರಂ ಕೃಷ್ಣವರ್ಣಂ ಕೃಷ್ಣಗಂಧಾನುಲೇಪನಂ ಕೃಷ್ಣಯಜ್ಞೋಪಹಿತಂ ಚ ನಮಾಮಿ ಋಣಮುಕ್ತೈ ಪೀತಾಂಬರಂ ಪೀತವರ್ಣಂ ಪೀತಗಂಧಾನುಲೇಪನಂ ಪೀತಪುಷ್ಪೈ ಮಹಾಪೂಜ್ಯಮಾನಂ ನಮಾಮಿ ಋಣಮುಕ್ತೈ ಸರ್ವಾತ್ಮಕಂ ಸರ್ವವರ್ಣಂ ಸರ್ವಗಂಧಾನುಲೇಪನಂ ಸರ್ವಪುಷ್ಪೈ ಪೂಜ್ಯಮಾನಂ ನಮಾಮಿ ಋಣಮುಕ್ತೈ ಏತ ಋಣಂ ಹರಂ ಸ್ತೋತ್ರಂ
त्रिशन्धं य पठेन्नर षडम्माशम्भ्यन्तरं तस्य ऋणं छेदौ न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देवदेवैशं वक्रतुण्डं महाबलं सुलक्षणं कृपासिन्धुं नमामि ऋणमुक्तये महागणपति वन्दे महासुतं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकं दन्तं मेकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सक्त सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं गन्धानुलेप रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतं ऋणं हरिस्तोत्रं त्रिशन्दं य पठेन् षडमाशम्भ्यन्तरं तस्य ऋणछेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपति वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतरणं हरं स्तोत्रं त्रिशन्दं य पठेन्नर षडमाशम्भ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तं मेकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतहरणं हरं स्तोत्रं त्रिशन्धं य पठेन्नर षडभाषम्भ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदेतदन्तं मेकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं शुक्ल सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतदऋणं हरं स्तोत्रं त्रिशन्धं य पठेन्नर षडभाषम्भ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्ते एकाक्षरं त्वदेतं मेकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्ते शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि ऋणमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्ते सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्ते एतऋणं हरं स्तोत्रं त्रिशन्दं य पठेन्नर षडमाशाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्ते महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्ते एकाक्षरं त्वदेतदन्तं मेकं ब्रह्मासनातनं
महाविघ्नं हरं देवं नमामि मृणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तये रक्ताम्बरं रक्तवर्णं गन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये एतरिणं हरं स्तोत्रं त्रिशन्नं यपठेन्नर षडमाशाभ्यन्तरं तस्य ऋणं छेदो न संजय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ओम स्मरामि देवदेवेशं भक्ततुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तये एकाक्षरं त्वदेदन्तं मेकं ब्रह्मासनादनं महाविघ्नं हरं देवं नमामि मृणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये एतारिणं हरं स्तोत्रं त्रिशन्नं यपठेन्नर षडवाशम्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ओं स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तये एकाक्षरं त्वदेदन्तं मेकं ब्रह्मासनातनं महाविघ्नं हरं देवं ऋणं नमामि मृणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये एतरिणं हरं स्तोत्रं त्रिशन्धं यपठेन्नर षडमाशाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ओं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तये एकाक्षरं त्वेकदन्तं मेकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि मृणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तये रक्ताम्बरं रक्तवर्णं गन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये एतरिणं हरं स्तोत्रं त्रिशन्नं यपठेन्नर षडमाशाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ओं स्मरामि देवदेवेशं रक्ततुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तये एकाक्षरं त्वदेदन्तं मेकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि मृणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धा नुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये एतरिणं हरं स्तोत्रं त्रिशन्नं यपठेन्नर षडभाषम्भ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ओं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तये एकाक्षरं त्वदेकदन्तं मेकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि मृणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये रक्तकृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये एतरिणं हरं स्तोत्रं त्रिशन्नं यपठेन्नर षडमाशाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ओं स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धौ नमामि मृणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं
तदीयं तु नमामि मृणमुक्तैः एकाक्षरं त्वमेदन्तं एकं ब्रह्मसनातनं महाविघ्नहरं देवं नमामि मृणमुक्तैः शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तैः रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तैः कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्तैः पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तैः सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तैः एतहरणं एतदृढं हरं स्तोत्रं त्रिशन्दं यप्पठेन्नर षडभाषभ्यन्तरं तस्य हरणं चेदोन संशय सहस्रदशकं गत्वा ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्तेत् महागणपति वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तेत् एकाक्षरं एकदन्तं मेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि मृणमुक्तेत् शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये एतऋणं हरं स्तोत्रं त्रिशन्दं यपठेन्नर षडमाशाभ्यन्तरे तस्य ऋणं चेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्तेत् महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तेत् एकाक्षरं त्वेकदन्तम् एकं ब्रह्मासनातनं महाविघ्नहरं देवं नमामि मृणमुक्तेत् शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तेत् रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तेत् कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्तेत् पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तेत् सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तेत् एतऋणं हरं स्तोत्रं त्रिशन्धं यपठेन्नर षडमाशभ्यन्तरं तस्य हरणं चेदोन संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धु नमामि मृणमुक्तेत् महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तेत् एकाक्षरं त्वदेदन्तम् एकं ब्रह्मासनातनं महाविघ्नहरं देवं नमामि मृणमुक्तेत् शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तेत् रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तेत् कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्तेत् पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तेत् सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तेत् एतदृढं हरं स्तोत्रं त्रिशन्दं यपठेन्नर षडमाशभ्यन्तरं तस्य हरणं चेदो न संशय सहस्रदशकं कृत्वा तूर्णमुक्तो धनी भवेत्। ॐ स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि मृणमुक्तेत् महागणपति वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तेत् एकाक्षरं त्वदेदन्तम् एकं ब्रह्मासनातनं महाविघ्नहरं देवं नमामि मृणमुक्तेत् शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तेत् रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तेत् कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्तेत् पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तेत् सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तेत् एतत् ऋणं हरं स्तोत्रं त्रिशन्दं यपठेन्नर षडवाशभ्यन्तरं तस्य ऋणं चेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। स्मरामि देवदेवेश वक्रतुण्ड महाबलम् षडक्षरं कृपासिन्धो नमामि मृणमुक्तेत् महागणपति वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तेत् एकाक्षरं त्वदेदन्तम् एकं ब्रह्मासनातनं महाविघ्नहरं देवं नमामि मृणमुक्तेत् शुक्लाम्बरधनं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तेत् रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तेत् कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि मृणमुक्तेत् पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्प पुष्पैः पूज्यमानं नमामि मृणमुक्तेत् सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तेत् एतऋणं हरं स्तोत्रं त्रिशन्दं यपठेन्नर षडभाषभ्यन्तरं तस्य ऋणं चेदो न संशय सहस्रः
दशकं कृत्वा ऋणमुक्तो धनी भवेत्। ओम स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्ते। महागणपतिं वन्दे महासेतु महाबलं एकमेवाद्वितीयं तु नमामि मृणमुक्ते। एकाक्षरं त्वदेदन्तम् एकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि मृणमुक्ते। शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि मृणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं यकृष्णयज्ञोपहितं च नमामि मृणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये। एतदृणं हरं स्तोत्रं त्रिशन्दं यः पठेन्नर षडमाशम्भ्यन्तरं तस्य ऋणं चेतो न संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्तये। महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तये। एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि मृणमुक्तये। शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि मृणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये। एतदृणं हरं स्तोत्रं त्रिशद्धं यः पठेन्नर षडमाशम्भ्यन्तरं तस्य मृणं चेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि मृणमुक्तये। महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तये। एकाक्षरं त्वेकदन्तं मेकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि मृणमुक्तये। शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि मृणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये। एतदृणं हरं स्तोत्रं त्रिशब्दं यः पठेन्नर षडवाशम्भ्यन्तरं तस्य ऋणं चेदो न संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि मृणमुक्तये। महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तये। एकाक्षरं त्वेकदन्तम् एकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि मृणमुक्तये। शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि मृणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये। एतदृणं हरं स्तोत्रं त्रिशब्दं यः पठेन्नर षडमाशम्भ्यन्तरं तस्य ऋणं चेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देवदेवेशं वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धुं नमामि मृणमुक्तये। महागणपति वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि मृणमुक्तये। एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि मृणमुक्तये। शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि मृणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि मृणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपहितं च नमामि मृणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि मृणमुक्तये। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि मृणमुक्तये। एतदृणं हरं स्तोत्रं त्रिशब्दं यः पठेन्नर षडवाशम्भ्यन्तरं तस्य मृणं चेदो न संशय सहस्रदशकम्।
कृत्वारिण मुक्तो धनी भवेत्। ओम स्मरे देव देवेश वक्रतुंड महाबलम त्रिलक्षणं कृपासिंधु नमामि ऋण मुक्तये महागणपति वंदे महासुते महाबलम एकमेवा द्वितीयं तु नमामि ऋण मुक्तये एकाक्षरं द्वैतं एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋण मुक्तये शुक्लाम्बरं शुक्रवर्णं शुक्लगंधानुलेपनं सर्वशुक्लमयं देवं नमामि ऋण मुक्तये रक्ताम्बरं रक्तवर्णं रक्तगंधानुलेपनं रक्तपुष्पै महापूज्यमानं नमामि ऋण मुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णांगगंधानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋण मुक्तये पीताम्बरं पीतवर्णं पीतागंधानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋण मुक्तये सर्वात्मकं सर्ववर्णं सर्वगंधानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋण मुक्तये देतद्रणं हरं स्तोत्रं त्रिशन्नं यपठेन्नरासनमाशंभ्यन्तरं दश ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋण मुक्तो धनी भवेत्। ओम स्मरान् देवि देवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धु नमामि ऋण मुक्तये महागणपतिं वन्दे महासुतं महाबलम् एकमेवा द्वितीयं तु नमामि ऋण मुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋण मुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धान् लेपनं सर्वशुक्लमयं देवं नमामि ऋण मुक्तये रक्ताम्बरं रक्तवर्णं गन्धान् लेपनं रक्तपुष्पै पूज्यमानं नमामि ऋण मुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णार्यग्नो भैतं च नमामि ऋण मुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पुष्प पीतपुष्प पूज्यमानं नमामि ऋण मुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋण मुक्तये एतरण एतत् ऋणं हरं स्तोत्रं त्रिशन्दं य पठेन्नर षडभाषन्तरं तस्य ऋणछेदो न संशय सहस्रदशकं कृत्वा ऋण मुक्तो धनी भवेत्। ओं स्मरामि देव देवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धु नमामि ऋण मुक्तये ओं महागणपति वंदे महासुतं महाबलं एकमेकवा द्वितीयं तु नमामि ऋण मुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋण मुक्तये शुक्लाम्बरं शुक्लवर्णं सुक्तगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋण मुक्तये रक्ताम्बरं वर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋण मुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋण मुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋण मुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋण मुक्तये एतरणं स्तोत्रं त्रिशन्दं य पठेन्नर षडमाशं निन्द्रं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋण मुक्तो धनी भवेत्। ओम स्मरामि देव देवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धु नमामि ऋण मुक्तये महागणपति वन्दे महासुते महाबलं एकमेवा द्वितीयं तु नमामि ऋण मुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋण मुक्तये रक्ताम्बरं सुखदवर्णं सुखदगन्धानुलेपनं सर्व शुक्लमयं देवं नमामि ऋण मुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋण मुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋण मुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋण मुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋण मुक्तये देतद्रणं स्तोत्रं त्रिशन्दं य पठेन्नर षडभाषं तरं दश ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋण मुक्तं धनी भवेत्। ओं स्मरामि देव देवेश महाकृतुण्ड महाबलं षडक्षरं कृपासिन्धु नमामि ऋण मुक्तये महागणपति वन्दे महासुते महाबलम् एकमेवा द्वितीयं तु नमामि ऋण मुक्तये एकाक्षरं त्वदेदन्तम् एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋण मुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋण मुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋण मुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्ण यज्ञोपवीतं च नमामि ऋण मुक्तये पीताम्बरं पीतवर्णं पीत पीतगन्धानुलेपनं पीतवसये पूज्यमानं नमामि ऋण मुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋण मुक्तये एतरणं स्तोत्रं त्रिशन्दं य पठेन्नर षडमाशंभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋण मुक्तो धनी भवेत्। स्मरामि देव देवेश महावक्रतुण्ड महाबल षडक्षरं कृपासिन्धु नमामि ऋण मुक्तये महागणपति वन्दे महास महासेतुं महाबलम् एकमेवा द्वितीयं तु नमामि ऋण मुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋण मुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋण मुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋण मुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं
पीतपुष्पं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतऋणं हरं स्तोत्रं त्रिशन्नं य पठेन्नर षडमाशाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देवे स्मरामि देव देवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि ऋणमुक्तये महागणपते वंदे महासुते महाबलम एकमेवा द्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदेतम् एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लां वरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं शुक्ल सर्वशुक्लमयं देवे नमामि ऋणमुक्तये शुक्लांबरं रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये एतदृणं हरं स्तोत्रं त्रिशन्दं य पठेन्नर षडमाशाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देव देवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि ऋणमुक्तये महागणपति स्तोत्रं महागणपति वंदे महासेतु महाबलम एकमेवा द्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदेतम् मेकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पं पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतदृणं स्तोत्रं त्रिशन्दं य पठेन्नर षडभाषाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देव देवेश वक्रतुण्ड महाबलं षडक्षरं षडक्षरं कृपासिन्धो नमामि ऋणमुक्तये महागणपति वन्दे महासुते महाबलं एकमेवा द्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदेकदन्तम् एकं सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतदृणं ह्रस्तोत्रं त्रिशन्दं य पठेन्नर षडमाशाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देव देवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि ऋणमुक्तये महागणपते वन्दे महासुते महाबलम् एकमेवा द्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदेदन्तम् एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवे नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये एतद्ऋणं स्तोत्रं त्रिशन्दं य पठेन्नर षडभाषाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देव देवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि ऋणमुक्तये महागणपति महागणपति वन्दे महासुते महाबलम् एकमेवा द्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदेदन्तम् एकं ब्रह्मासनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरधरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये एतदृणं स्तोत्रं नम्य पठेन्द्र षडभाषाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत् ॐ स्मरामि देव देवेश
स्मरामि देव देवेश वक्रतुंड महाबलं सरळचरं प्रभासिन्धु नमामि ऋणमुक्तये महागणपति मन्दे महासुते महाबलं एकमेव द्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं एकं दन्तं एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्रतं शुक्लवर्णं शुक्लगन्धान् लेपनं सर्वशुक्लमयं देवि नमामि ऋणमुक्तये शुक्लाम्रतं रक्ताम्बरं रक्तवर्णं रक्तगन्धान् लेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धान् लेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये देतद्रणं स्तोत्रं सन्दम्यपठेन्नर षडमाशम्यन्तरं दश ऋणं चेतून् संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत् नो स्मरामि देव देवेशव महाबलम् वक्रतुंड महाबलं सरळचरं कृपासिन्धु नमामि ऋणमुक्तये महागणपति मन्दे महासुते महाबलं एकमेव द्वितीयं तु नमामि ऋणमुक्तये देगाक्षरं त्वदेदन्तम् एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्रतं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतरणं ऋणं स्तोत्रं त्रिशन्दं यपठेन् षडमाशम्भ्यन्तरं तस्य ऋणं चेतोन् संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत् ॐ स्मरामि देव देवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये महागणपति मन्दे महासुते महाबलम् एकमग्रद्वितीयं तु नमामि ऋणमुक्तये एकवक्षरं त्वदेकं ब्रह्मसनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतरणं स्तोत्रं स्तोत्रयपठेन्नर षडमाशम्यन्तर दश ऋणं चेदोन संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत् ॐ स्मरामि देव देवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये महागणपति वन्दे महासुते महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदन्तिकं ब्रह्मणा सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतदरणं स्तोत्रं सन्दं यपठेन्नर षडमाशम्यन्तरं तस्य ऋणं चेदोन् संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देव देवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये महागणपति मन्दे महासुते महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदेकमेकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपूज्यमानं नमामि ऋणमुक्तये एतरणं स्तोत्रं त्रिशन्दं यपठेन्नर षडमाशम्यन्तरं तस्य ऋणं चेतोन् संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देव देवेशरव वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये महागणपति मन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरम् एकाक्षरं त्वकेदन्तम् एकं ब्रह्म सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये रक्ताम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये एतदरणं स्तोत्रं त्रिशन्दं यपठेन्नर षडमाशम्भ्यन्तरं तस्य ऋणं चेदोन संशय सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् ॐ स्मरामि देव देवेश
वक्रतुंड वक्रतुंड महाबलम षडक्षरम कृपासिन्धो नमामीर्णमुक्ते महागणपतिं वंदे महास्वते सेतुं महाबलम एकमेवा द्वितीयं तु नमामीर्णमुक्ते एकाक्षरं तु देदन्तं मेकं ब्रह्मासनातनं विघ्नहरं देवं नमामीर्णमुक्ते शुक्लामृतं सुखदवर्णं सुखदगन्धानुलेपनं सर्वशुक्लमयं देव नमामीर्णमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामीर्णमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयुग्नोभीतं च नमामीर्णमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामीर्णमुक्ते सर्वात्मकं सर्वर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामीर्णमुक्ते एतर्हणं ऋणं हरं स्तोत्रं त्रिशन्दं यपठेन्नर षडभाषम्यन्तरं दश ऋणं छेदोन संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत् ॐ स्मरामि देव देवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामीर्णमुक्ते महागणपते स्तोत्रं महागणपति वन्दे महासुतं महासुरम् महाबलम एकमेवा द्वितीयं तु नमामीर्णमुक्ते एतदक्षरं द्वैतम् एकं ब्रह्मासनातनं महाविघ्नहरं देवं नमामीर्णमुक्ते शुक्लामृतं सुखदवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामीर्णमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामीर्णमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामीर्णमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामीर्णमुक्ते सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामीर्णमुक्ते एतदहरणं स्तोत्रं त्रिशन्दं यपठेन्न षडभाषम्यन्तरं सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत् ॐ स्मरामि देव देवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामीर्णमुक्ते महागणपति वन्दे महासुते महाबलं मा एकमेवा द्वितीयं तु नमामीर्णमुक्ते एकाक्षरमेकम् एकं ब्रह्मासनातनं महाविघ्नहरं देवं नमामीर्णमुक्ते शुक्लामृतं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामीर्णमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामीर्णमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामीर्णमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामीर्णमुक्ते सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं पूज्यमानं नमामीर्णमुक्ते एतदरणं स्तोत्रं त्रिशन्दं यपठेन षडभाषं यन्त्रदश ऋणं छेदोन संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत् ॐ स्मरामि देव देवेश वक्रतुण्ड महाबलं कृपासिन्धो नमामीर्णमुक्ते महागणपति स्तोत्रं सेतु महाबलं एकमेकं तु नमामीर्णमुक्ते एकाक्षरं तु एकं ब्रह्मासनातनं महाविघ्नहरं देवं नमामीर्णमुक्ते शुक्लामृतं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामीर्णमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामीर्णमुक्ते कृष्णामरणं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामीर्णमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पुष्पैः पूज्यमानं नमामीर्णमुक्ते सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामीर्णमुक्ते एतदेरणं स्तोत्रं त्रिशन्दं यपठेन्न षडमाशम्यन्तरं दश ऋणं छेदोन संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत् ॐ स्मरामि देव देवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामीर्णमुक्ते महागणपते वन्दे महासुते महाबलं एकमेवाद्वितीयं तु नमामीर्णमुक्ते एकाक्षरं त्वदेकं मेकं ब्रह्मासनातनं विघ्नहरं देवर्णमुक्ते शुक्लामृतं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामीर्णमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामीर्णमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामीर्णमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामीर्णमुक्ते सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामीर्णमुक्ते एतदन्नडं स्तोत्रं त्रिशन्दं यपठेन्न षडभाषम्यन्तरं दश ऋणं छेदोन संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत् ॐ स्मरामि देव देवेश वक्रतुण्ड वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामीर्णमुक्ते महागणपति वन्दे महासते महाबलं एकमेकद्वितीयं तु नमामीर्णमुक्ते एकाक्षरं तु एकं ब्रह्मणा सनातनं महाविघ्नहरं देवं नमामीर्णमुक्ते शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामीर्णमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामीर्णमुक्ते कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामीर्णमुक्ते पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतवर्णं पूज्यमानं नमामीर्णमुक्ते सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामीर्णमुक्ते एतदरहणं स्तोत्रं त्रिशन्दं यपठेन्न षडभाषम्भ्यन्तरं दश ऋणं छेदोन संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत् स्मरामि देव देवेश महावक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामीर्णमुक्ते महागणपति वन्दे महासुते महाबलं एकमेवा द्वितीयं तु नमामीर्णमुक्ते एकाक्षरं त्वेकं दन्तं एकं ब्रह्मसनातनं महाविघ्नहरं देवं नमामीर्णमुक्ते शुक्लामृतं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामीर्णमुक्ते रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामीर्णमुक्ते
కృష్ణాంబరం కృష్ణవర్ణం కృష్ణగంధానులేపనం కృష్ణయోగ్నో ఇదం చ నామీరణముక్తై పీతాంబరం పీతవర్ణం పీతగంధానులేపనం పీతపుష్పై పూజ్యమానం నమామీరణముక్తై సర్వాత్మకం సర్వర్ణం సర్వగంధానులేపనం సర్వపుష్ప పూజ్యమానం నమామీరణముక్తై దేదారణం స్తహరం స్తోత్రం త్రిషందం యపడే నరసరవాశంభ్యంతరం దశ రణం చైదోన సంశయ సహస్రదశకం కృత్వా తు ఋణముక్తో ధని భవేత్. ఓం స్మరామి దేవ దైవస్య మకృతుండ మహాబలం సృఢకరం కృపాసింధు నమామీరణముక్తై మహాగణపతి వందే మహాసేతు మహాబలం ఏకమేవాద్వితీయం తు నమామీరణముక్తే ఏకాక్షరం ఏకదంతం ఏకం బ్రహ్మ సనాతనం మహావిఘ్నం హరం దేవం నమామీరణముక్తే శుక్లాంబరం శుక్లవర్ణం శుక్లగంధానులేపనం సర్వశుక్లమయం దేవం నమామీరణముక్తే రక్తాంబరం రక్తవర్ణం రక్తగంధానులేపనం రక్తపుష్పై పూజ్యమానం నమామీరణముక్తే కృష్ణాంబరం కృష్ణవర్ణం కృష్ణగంధానులేపనం కృష్ణయజ్ఞోపేతం చ నమామీరణముక్తే పీతాంబరం పీతవర్ణం పీతగంధానులేపనం పీతపుష్పై పూజ్యమానం నమామీరణముక్తే సర్వాత్మకం సర్వర్ణం సర్వగంధానులేపనం సర్వపుష్పై పూజ్యమానం నమామీరణముక్తే దేదేదమ్ స్తోత్రం త్రిశందం యపఠన్నర సృఢభాషమ్యంతరం దశ ఋణం చేదోన్ సంజయ సహస్రదశకం కృత్వా తు ఋణముక్తో ధని భవేత్. ఓం స్మరామి దేవ దేవేశ వక్రతుండ మహాబలం సృఢక్షరం కృపాసింధు నమామీరణముక్తే మహాగణపతి వందే మహాసేతు మహాబలం ఏకమేవాద్వితీయం తు నమామీరణముక్తే ఇదాక్షరం త్వయేకదంతం ఏకం బ్రహ్మ సనాతనం మహావిఘ్నం హరం దేవం నమామీరణముక్తే శుక్లాంబరం శుక్లవర్ణం శుక్లగంధానులేపనం సర్వశుక్లమయం దేవం నమామీరణముక్తే రక్తాంబరం రక్తవర్ణం రక్తగంధానులేపనం రక్తపుష్పై పూజ్యమానం నమామీరణముక్తే కృష్ణాంబరం కృష్ణవర్ణం కృష్ణగంధానులేపనం కృష్ణయజ్ఞోపేతం చ నమామీరణముక్తే పీతాంబరం పీతవర్ణం పీతగంధానులేపనం పీతపుష్పై పూజ్యమానం నమామీరణముక్తే సర్వాత్మకం సర్వర్ణం సర్వగంధానులేపనం సర్వపుష్పై పూజ్యమానం నమామీరణముక్తే ఏదరణం స్తోత్రం త్రిశందం యపటేన్నర సృఢమాశంభ్యంతరం దశ చేతోన్ సంశయ సహస్రదశకం కృత్వా తు ఋణముక్తో ధని భవేత్. ఓం స్మరామి దేవ దేవేశ వక్రతుండ మహాబలం ఏ షడక్షరం కృపాసింధు నమామీరణముక్తే మహాగణపతి వందే మహాసేతు మహాబలం ఏకమేవాద్వితీయం తు నమామీరణముక్తే ఏకాక్షరం త్వదేదంతం మేకం బ్రహ్మ సనాతనం మహావిఘ్నం హరం దేవం నమామీరణముక్తే రుక్తాం శుక్లాంబరం శుక్లవర్ణం శుక్లగంధానులేపనం సర్వశుక్లమయం దేవం నమామీరణముక్తే రక్తాంబరం రక్తవర్ణం రక్తగంధానులేపనం రక్తపుష్పై పూజ్యమానం నమామీరణముక్తే కృష్ణాంబరం కృష్ణవర్ణం కృష్ణగంధానులేపనం కృష్ణయజ్ఞోపేతం చ నమామీరణముక్తే పీతాంబరం పీతవర్ణం పీతగంధానులేపనం పీతపుష్పై పూజ్యమానం నమామీరణముక్తే సర్వాత్మకం సర్వర్ణం సర్వగంధానులేపనం సర్వపుష్పై పూజ్యమానం నమామీరణముక్తే ఏతహరణం ఏతం ఋణం హరం స్తోత్రం త్రిశందం య పఠేంద్ర షడమాశంభ్యంతరం తస్య ఋణం ఛేదోన సంశయ సహస్రదశకం కృత్వా తు ఋణముక్తో ధని భవేత్. ఓం స్మరామి దేవ దేవేశ వక్రతుండ మహాబల షడక్షరం షడక్షరం కృపాసింధు నమామీరణముక్తే మహాగణపతి వందే మహాసేతు మహాబలం ఏకమేవాద్వితీయం తు నమామీరణముక్తయే ఏకాక్షరం త్వదేదంతం ఏకం బ్రహ్మ సనాతనం మహావిఘ్నం హరం దేవం నమామీరణముక్తే శుక్లాంబలం శుక్లవర్ణం శుక్లగంధానులేపనం సర్వశుక్లమయం దేవం నమామీరణముక్తే రక్తాంబరం రక్తవర్ణం రక్తగంధానులేపనం రక్తపుష్పై పూజ్యమానం నమామీరణముక్తే కృష్ణాంబరం కృష్ణవర్ణం కృష్ణగంధానులేపనం కృష్ణయజ్ఞోపేతం చ నమామీరణముక్తే పీతాంబరం పీతవర్ణం పీతగంధానులేపనం పీతపుష్పై పూజ్యమానం నమామీరణముక్తే సర్వాత్మకం సర్వర్ణం సర్వగంధానులేపనం సర్వపుష్పై పూజ్యమానం నమామీరణముక్తే ఏతరణం స్తోత్రం శ్రీషందం యపఠేన్నర షడభాషమ్యంతరం దశ ఋణం చేతోన్ సంశయ సహస్రదశకం కృత్వా తు ఋణముక్తో ధని భవేత్. ఓం స్మరామి దేవ దేవేశ వక్రతుండ మహాబలం సృఢక్షరం కృపాసింధు నమామీరణముక్తే మహాగణపతి మందే మహాసేతు మహాబలం ఏకమేవాద్వితీయం తు నమామీరణముక్తే ఏకాక్షరం త్వదేకం బ్రహ్మ సనాతనం మహావిఘ్నం హరం దేవం నమామీరణముక్తే శుక్లాంబరం శుక్లవర్ణం శుక్లగంధానులేపనం సర్వశుక్లమయం దేవం నమామీరణముక్తే రక్తాంబరం రక్తవర్ణం రక్తగంధానులేపనం రక్తపుష్పై పూజ్యమానం నమామీరణముక్తే కృష్ణాంబరం కృష్ణవర్ణం కృష్ణగంధానులేపనం కృష్ణయజ్ఞోపేతం చ నమామీరణముక్తే పీతాంబరం పీతవర్ణం పీతగంధానులేపనం పీతపుష్పై పూజ్యమానం నమామీరణముక్తే సర్వాత్మకం సర్వర్ణం సర్వగంధానులేపనం సర్వపుష్ప పూజ్యమానం నమామీరణముక్తే దేదహరణం హరం స్తోత్రం త్రిశందం యపడేన్నర సృఢమాశంభ్యంతరం దశ ఋణం సహస్రదశకం కృత్వా తు ఋణముక్తో ధని భవేత్. ఓం స్మరామి దేవ దేవేశ స్మరామి దేవ దేవేశ వక్రతుండ మహాబలం షడక్షరం కృపాసింధు నమామీరణముక్తే మహాగణపతి వందే మహాసుదే మహాబలం ఏకమేవాద్వితీయం తు నమామీరణముక్తే ఏకాక్షరం త్వదేదకం ఏకం బ్రహ్మ సనాతనం మహావిఘ్నహరం దేవం నమామీరణముక్తే శుక్లాంబరం శుక్లవర్ణం శుక్లగంధానులేపనం సర్వశుక్లమయం దేవం నమామీరణముక్తే రక్తాంబరం రక్తవర్ణం రక్తగంధానులేపనం రక్తపుష్పై పూజ్యమానం నమామీరణముక్తే కృష్ణాంబరం కృష్ణవర్ణం కృష్ణగంధానులేపనం కృష్ణయజ్ఞోపేతం చ నమామీరణముక్తే పీతాంబరం పీతవర్ణం
पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पपूज्यमानं नमामि ऋणमुक्तये एतद्धरणं स्तोत्रं त्रिशन्दं व्यपठेन् षडभाषाभ्यन्तरं दश ऋणं छेदोन् संशय सातरदशिकं कृत्वा तु ऋणमुक्तो धनी भवेत्। स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि ऋणमुक्तये महागणपते वन्दे महासेतु महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वदेदन्तम् एकं ब्रह्मा सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्रामलं शुक्लवर्णं शुक्लगन्धान्लेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्तामलं रक्तवर्णं रक्तगन्धान्लेपनं वरदपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णामलं कृष्णवर्णं कृष्णगन्धान्लेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धान्लेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धान्लेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये देतहरणं स्तोत्रं त्रिशन्दं व्यपठेन् षडभाषं व्यतरं तस्य ऋणं छेदोन् संशय सहस्रदशकं तदो कृत्वा ऋणमुक्तो भवेत्। ॐ मह स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि ऋणमुक्तये महागणपते वन्दे महासेतु महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं देकं ब्रह्मणं सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लामृतं शुक्लवनं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्तामरं रक्तवर्णं गन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णामरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्प पूज्यमानं नमामि ऋणमुक्तये एतद् ऋणं हरं स्तोत्रं त्रिशन्दं व्यपठेन्नर षडभाषाभ्यन्तरं तस्य ऋणं छेदो न संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो ऋणमुक्तये महाबले महागणपति वन्दे महासेतु महाबलम् एकमेवाद्वितीयम् एकमेव ॐ स्मरामि देवदेवेश महावक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि ऋणमुक्तये महागणपति वन्दे महासेतु महाबलमेकमेकाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं देकं मेकं ब्रह्मा सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये सुलामलं शुक्लवर्णं रक्तगन्धानुलिप्तां सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्तामरं रक्तवर्णां रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णामरं कृष्णवर्णां कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्वणां सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतहरणं हरं स्तोत्रं त्रिशन्दं व्यपठेन् षडभाषाभ्यन्तरं तस्य ऋणं छेदोन् संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि ऋणमुक्तये महागणपते वन्दे महासेतु महाबलम् एकमेकाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वमेकम् एकं ब्रह्मासनातनं महाविघ्नं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लामृतं शुक्लवर्णं शुक्लगन्धानुलेपनं शुक्ल सर्वशुक्लमयं देवं नमामि ऋणमुक्तये शुक्लामरं रक्तामरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णामरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतहरणं स्तोत्रं त्रिशन्दं व्यपठेन् षडभाषाभ्यन्तरं तस्य ऋणं छेदोन् संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत्। ॐ स्मरामि देवदेवेश वक्रतुण्ड महाबलं षडक्षरं कृपासिन्धो नमामि ऋणमुक्तये महागणपते वन्दे महासेतु महाबलम् एकमेकाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वमेकं ब्रह्मणा सनातनं महाविघ्नं हरं देवं नमामि ऋणमुक्तये शुक्लामलं शुक्लवर्णां शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्तामलं रक्तवर्णां रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णामरं कृष्णवर्णां कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीतामरं पीतवर्णां पीतगन्धानुलेपनं पीतपुष्पैः रक्तमुक्तये सर्वात्मकं सर्ववर्णां सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतत् ऋणं हरं स्तोत्रं त्रिशन्दं व्यपठेन्नर षडभाषाभ्यन्तरं तस्य ऋणं छेदोन् संशय सहस्रदशकं कृत्वा तु ऋणमुक्तो धनी भवेत्। ॐ अद्य पूर्वोच्चारित्रमेवं गृहगुणमसीनं विशिष्टायां शुभपुण्यस्थितौ यजमानस्य श्रुतिसिद्धनुरः पिशिविग्रुला यजमानाय भोगं तथा च महाश्वेताराय मोद्गिल्यः यजमानः गोत्राय भोगं
इंद्रजीत सिंहसेनी भेले गोत्र भेले गोत्राय यजमान द्वारा भोगम वेंकटेश्वर मिसरो भारद्वाज गोत्राय गोत्राय यजमानाय भोगम सार्नीर्कधराः मुदुहुकुल्यः यजमानद्वारा भोगम श्रुतिसिद्धनुरः पिशिविग्रुला गोत्राय यजमानाय वस्त्रम सुभासचन्द्रसिंहकश्यप गोत्राय यजमानाय वस्त्रम कौशिकचक्रवर्ती कृष्णात्रेया यजमान वस्त्रम रीताव्रता करह सांडिल्य गोत्रह यजमानाय वस्त्रम चंद्रशेखर शर्माह सांडिल्य गोत्राय वस्त्रम कपिल अशोक दास गुप्ता बाघ गोत्राय वस्त्रम शार्निक धरा मुदुकुल्यह गोत्राय वस्त्रम महागणपति देवताः नैवेद्यं भोगं वस्त्रं यजमानद्वाराः आचारिष्ये ृणिया नदी सर्वयामी।